योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यं। श्रीगुरुभ्यो नमः। नमस्सभाये साध्यक्षाये विश्ववैदिक विज्ञान सम्मेलनस्य सम्प्रति विद्यमानस्य सत्रस्य अध्यक्षाः एवं च पुरतः विद्यमानाः अस्माकं गुरुचरणाः आचार्याः राणी सदाशिवमूर्ति महाभागाः अन्ये च अस्माकं सर्वेषाम् आदर्शभूताः आचार्याः उपस्थिताश्च अन्य विद्वांसः भवतः सर्वान् प्रणम्य सम्प्रति प्राप्तेस्मिन् प्रसंगे अस्माकं वैदिकवाङ्मये याः मानसोपचारचिकित्साः वर्तन्ते ताः चिकित्साः अवलम्ब्य यथामति स्वविचारान् अत्र उपस्थापयामि। शरीरमाद्यं खलु धर्मसाधनम् इति इयम् उक्तिः शरीरस्य तद्योगेन च आरोग्यस्य महत्त्वं ब्रवीति। यतो हि आरोग्यपूर्णमेव शरीरं धर्मसाधनं भवितुम् अर्हति इति प्राचां वाचां सारः। तच्च आरोग्यं न केवलं शारीरिकम् अपितु मानसिकमपि भवति। शरीरेण मनसा च स्वस्थः अभीष्टं साधितुं शक्नोति। अतएव योगशास्त्रे परमलक्ष्यपर्यन्तं गन्तुं व्याध्यादि अन्तरायाः तथा दुःखदौर्मन्यस्यादि विक्षेपसहभुवः विघ्नत्वेन सूचिताः। एतेषाम् अन्तरायाणां तथा विक्षेपसहभुवानां योगेन मनुष्याः अभीष्टं धर्मं नाम कर्तव्यं साधितुं न शक्नुवन्ति। उक्तं च चरकसंहितायां धर्मार्थकाममोक्षाणाम् आरोग्यं मूलमुत्तमं रोगास्तस्यापहर्तारः श्रेयसो जीवितस्य च। अतएव आरोग्यपूर्णमेव शरीरं सर्वतोपरि धर्मसाधनम् इति भारतीयसंस्कृतेः सारः। तर्हि किमिदम् आरोग्यं नाम इति विचिकित्सायाम् अरोगस्य भावः इति आरोग्यं। सकलरोगेभ्यः मुक्तिरेव आरोग्यम् इत्युच्यते। तत्र न केवलं शारीरिकं रोगः अपितु मानसिकरोगोऽपि अन्तर्भवति। अतएव सुश्रुतसंहितायाम् आरोग्यस्य उत्तमां स्थितिं प्रतिपादयन्तः आचार्याः स्वास्थ्यलक्षणम् एवं कथयन्ति। समदोषः समाग्निश्च समधातु मलक्रियः प्रसन्नात्मेन्द्रियमनः स्वस्थ इत्याभिधीयते इत्यवदन्। वातपित्तकफादित्रयाणां दोषाणां जाठराग्नि भूताग्नि धात्वग्नीति त्रयाणाम् अग्निनां मलमूत्रस्वेदस्य तथा रक्त रसरक्तमांसमेधास्थिमज्जा शुक्रादीनां सप्तधातूनां समत्वमेव अत्र उच्यते। एवमेव प्रसन्नं मनः प्रसन्नानि इन्द्रियाणि प्रसन्नश्च आत्मा इति यस्य वर्तते सः स्वस्थः रोगरहितः इत्युच्यते। जन्मना लब्धसत्ताकस्य प्रत्येकं पुरुषस्य शारीरिकं तथा मानसिकम् इति उभयविधरोगराहित्यम् आद्यकर्तव्यम् इति शास्त्रसिद्धान्तः। अयमत्र अस्ति विशेषः यत् स्वास्थ्यस्य येयं परिभाषा षष्ठशताब्द्याम् आचार्यैः उपस्थापिता सा च परिभाषा आधुनिकैः 20 शताब्द्यां निर्धारिता। आङ्ग्लभाषायां स्वास्थ्यं हेल्थ इति शब्देन उच्यते। अयं च शब्दः प्राचीनाङ्ग्लपदात् हिल् इत्यस्मात् उत्पन्नः। आदौ एतत् पदस्य निर्वचनवेलायाम् उक्तमासीत् यत् हेल्थ मीन्स् स्टेट ऑफ बीइंग साउंड स्पेशल द फिजिकल बॉडी। किन्तु गच्छता कालेन परिभाषायाः अव्याप्तिदोष निवारणाय 1948 मध्ये विश्वस्वास्थ्यसंघटनेन न केवलं शारीरिकम् अपितु मानसिकरोगराहित्यमपि तत्र संयोज्य अस्मत्पूर्वजैः उपस्थापिता व्याख्या एव अनुमता। अधुना तु हेल्थ इज अ स्टेट ऑफ कंप्लीट फिजिकल मेंटल एंड सोशल वेल-बीइंग एंड नॉट मेयरली द एब्सेंस ऑफ डिसीज और इन्फर्मिटी इति परिभाषा स्वीक्रियते। या च षष्ठशताब्द्यामेव सुश्रुतसंहितायां प्रसन्नात्मेन्द्रियमनः स्वस्थ इत्यत्र निरूपिता। एवं च प्रसन्नं मनः प्रसन्नानि इन्द्रियाणि प्रसन्नश्च आत्मा इति यस्य वर्तते सः स्वस्थः रोगरहितः इत्युच्यते। तत्र किं नाम रोगः किञ्चास्य स्वरूपम् इति पृच्छायाम् उच्यते सुश्रुतसंहितायां। तद्दुःखसंयोगाः व्याधयः उच्यन्ते। ताश्चतुर्विधाः आगन्तवः शारीराः मानसाः स्वाभाविकाश्चेति। आगन्तवो अभिघातनिमित्ताः शारीरास्तु अन्नपानादिमूलाः वातपित्तकफशोणित सन्निपात वैषम्य निमित्ताः मानसास्तु क्रोध शोक भय हर्ष विषाद ईर्ष्या अभ्यसूया दैन्य मात्सर्य काम लोभ प्रभृतयः
इच्छाद्वेषभेदैर्भवन्ति स्वाभाविकास्तु क्षुत्पिपासा जरामृत निद्रा प्रकृतयः इति ते मनश्शरीराधिष्ठानाः चतुर्विध रोगाः शरीरं तथा मनः आश्रित्य भवन्ति एतेषां रोगाणां शान्त्यर्थं निग्रह हेतुरूपेण सम्यक्तया प्रयुक्ताः संशोधन संशमन आहाराचाराः वर्णिताः सन्ति। एतेषु चतुर्विध प्रकारेषु मानसिक रोगाणां स्वरूपं तत्शमनोपायाश्च प्राचीन संस्कृत वाङ्मये बहु कालात् प्रागेव वर्णिताः सन्ति। ते च सम्प्रति आधुनिक वैदिकीय शास्त्रेषु अपि अङ्गीकुर्वन्ति। चरक महर्षयः चरक संहितायां न केवलं मानसिक रोगाणां अपितु समेषां रोगाणां कारणत्वेन प्रज्ञापराध संकल्पनाम् उपस्थापयन्ति। धी धृति स्मृति विभ्रष्टः कर्म यत् कुरुते अशुभं प्रज्ञापराधं तं विद्या सर्वदोष प्रकोपनम् इति एवम् उच्यते। अतः प्रज्ञापराधः सर्वेषां रोगाणां मूलं भवति इति तत्र तैः निर्धारितं। सम्प्रति केवलं मानसिक रोगम् अवलम्ब्य अहं यथामति अत्र वक्ष्यामि। सम्प्रति कोऽयं मानसिक रोगः इति आधुनिक वैदिक शास्त्रीयानुसारं पश्यामः। A wide range of conditions that affect mood, thinking and behavior. मानसिक रोगो नाम मनसः तादृशी स्थितिः या मनुजस्य मनोदशां स्वभावं विचारं वा परिवर्तयति इति। चरकवर्यानुसारम् एतादृशः मानसिक रोगाः प्रज्ञापराधवशात् उत्पद्यन्ते। ते कथयन्ति यत् धी धृति स्मृत्यादीनां भ्रष्टत्वे सति मनुजः अशुभं कर्म कर्तुं प्रवर्तते तदा एव तस्य शारीरिक दोषाः मानसिक दोषाः प्रकुपिताः भवन्ति। एतादृशं दुष्कर्माचरणमेव प्रज्ञापराधपदेन सूचितमस्ति। अतएव प्रज्ञापराधो हि मूलं रोगाणाम् इति चरकोक्तिः। एतस्य प्रज्ञापराधदोषात् समुत्पन्नस्य मानसिक रोगस्य उपशमनार्थं मानसो ज्ञानविज्ञान धैर्य स्मृति समाधिभिः इति वाक्येन आत्मज्ञानं विज्ञानं धैर्यं स्मृतिः तथा समाधिः एतैः मानसिक रोगात् निवृत्तिः जायते इति सूचितम्। वाग्भटेनापि धीधैर्यात्मविज्ञानं मनोदोषौषधं परम् इति उक्त्वा अङ्गीकारः तत्र प्रदर्शितः। मानसिक रोगाणां कारणं मन एव इति शास्त्राधारेण अवगन्तुं शक्नुमः। अतः मनसः स्वास्थ्यं प्रसन्नता च आरोग्यपूर्णजीवनाय अत्यन्तम् आवश्यकं वर्तते। मनोरोगस्य कारणं मनः, अतः तत् रोगस्य चिकित्सा अपि मनसा एव भवेत्। अथर्ववेदे नैकत्र मानसिक रोगाणां विवरणं तथा तस्य चिकित्सा प्राप्यते। वरुणदेवः मनोवैज्ञानिक रूपेण चिकित्सां कृतवान् इति सन्दर्भं पश्यामः। त्वं कथं महे अशुराय अब्रवीरियः कथं पित्रे हरये त्वेष्णुम्नः पृश्निं वरुणदक्षिणां ददावान् पुनर्मघत्वं मनसा चिकित्सी। हे शक्तिसम्पन्न वरुण, त्वं सूर्याय दक्षिणां ददासि एवं मनसा चिकित्सां करोसि इत्येवं रूपेण मानसिक चिकित्साशास्त्रं बीजरूपेण द्रष्टुं शक्यते। सम्प्रति अथर्ववेदानुसारं मानसिक चिकित्सा विषये किञ्चित् पश्यामः। वस्तुतः अथर्ववेदे रोगानुगुणं चिकित्सा विभागादिकं तत्र न कृतं वर्तते। तत्र एकस्यैव रोगस्य बह्व्यः चिकित्साः सन्ति, तथा एकैव चिकित्सा बहूनां रोगाणाम् उपशमनार्थं प्रतिपादिता अस्ति। तत्र विशेषतः मंत्रविद्या, संकल्पचिकित्सा, संदेशचिकित्सा, संवशीकरणचिकित्सा, ब्रह्मकवचम्, आश्वासना एवं उपचारः, प्रायश्चित्तानि, तत्र च पुनः स्वीकरोक्तिः, तपः, त्यागः इति बह्व्यः चिकित्साः प्रतिपादिताः। एताः सर्वाः चिकित्साः मानसिकं स्वास्थ्यम् अवलम्ब्य वर्तन्ते, अतः मानसिकचिकित्सा इति कथ्यन्ते। तत्र आदौ मंत्रचिकित्सा इति विषयम् अवलम्ब्य अहं किञ्चित् वदामि। मननात् त्रायते इति मन्त्रः। मंत्रविद्या इति चिकित्सायाः मुख्यम् अङ्गं भवति। मन्त्रः इति केवलं पदम् अथवा अर्थपूर्णशब्दानां समूहो वा नास्ति। कपिलशास्त्रिणः लिखन्ति, मंत्र इज द साउंड बॉडी ऑफ पावर चार्ज्ड विथ द इंटेंस वाइब्रेशंस of the spiritual personality of the creator or the seer of mantra. मंत्रस्तु एका त्रिकालाभादिता अव्यक्त रूपा शक्तिः या ऋषिभिः साक्षात्कृता शब्दयोगेन आकारं प्रदाय च प्रकाशिता इति। एतेषां शक्तिस्वरूप मंत्राणां मानसिक चिकित्सार्थं महान् उपयोगः क्रियते। ममायं वस्तुतः अस्माकं ग्रामस्य कश्चन मम अनुभवः वर्तते। मंत्रविद्यया कथम् उपचारः भवति। पूर्वम् अस्माकं काले कश्चन वृद्धः आसीत्, तस्य तु तादृशं सामर्थ्यम् आसीत्। ग्रामे कस्यापि विषबाधा भवति चेत् तस्य गृहं नयन्ति स्म। स च मन्त्रद्वारा विषबाधायाः प्रभावं न्यूनं करोति स्म। स च साक्षात्कृतः विषयः। एवं च मन्त्रविद्यया रोगनिवारणं कर्तुं शक्यते इति अस्माभिः अवगन्तुं शक्यते। एवं
तेन मान्त्रिकेण उच्चारितमन्त्रैः विषप्रभावः न्यूनः भवति स्म। अतः ग्रामे कस्यापि सर्पविषबाधा भवति चेत् तत् समीपं बाधितं नयन्ति स्म। अतः मन्त्राणां काचित् शक्तिः वर्तते यया व्याधिग्रस्तस्य रोगोपशमः भवति। एते मन्त्राः भिन्नभिन्नप्रकारैः भिन्नभिन्नप्रयोजनेषु उपयुज्यन्ते। तत्र केचन मन्त्राः विशिष्टचिकित्सार्थमपि उपयुज्यन्ते। अधुना मनोरोगविषये याः चिकित्साः सन्ति तत्र काश्चन चिकित्साः अत्र प्रदर्श्यन्ते। आदौ सङ्कल्पचिकित्सा। आधुनिकमानसोपचारशास्त्रे तस्य एटोसजेशन् इति नामान्तरं वर्तते। सङ्कल्पो नाम आत्मबलम् अथवा इच्छाशक्तिः। मनोविज्ञानदृष्ट्या एतस्य स्ट्रेंथ ऑफ ईगो इति कथ्यते। अनया पद्धत्या रुग्णः स्वयमेव आत्मानं स्वस्थं कर्तुं प्रयतते। सातवळेकर महोदयाः अथर्ववेदभाष्ये लिखन्ति, रुग्णः स्वशरीरस्य सर्वोत्तमः वैद्यः वर्तते। स्वशरीरस्थं रोगं समीकर्तुं तस्य विशेषसामर्थ्यं भवति। एषा पद्धतिः व्यष्टिसमष्टिरूपेण उपयोक्तुं शक्यते। सङ्कल्पशक्त्या रुग्णः स्वात्मानं सामर्थ्यम् उत्साहं च प्रदाय रोगशान्त्यर्थं स्वकीयम् आत्मबलम् उन्नयति। मन एव मनुष्याणां कारणं बन्धमोक्षयोः इति उपनिषदुक्तिः। अतः रोगस्य कारणं यदि मनः चेत् तस्य रोगनिवारणस्यापि कारणं मन एव भवति। अतः रोगात् मोक्षार्थं मनसः सामर्थ्यम् एधितव्यं। तत्र च विद्यमाना दुर्वासना निष्कासनीया भवति। अत एव वैदिकवाङ्मये तन्मे मनः शिवसङ्कल्पमस्तु इति प्रार्थना वर्तते। एवमेव अन्यत्रापि परोऽपेहि मनस्ताप किमशस्तानि शंससि परेहि नत्वा कामये वृक्षां वनानि संचर गृहेषु गोषु मे मनः इत्यत्र मानसिक पापानां निर्गमनार्थं प्रयत्नः क्रियते। तत्र कारणं किमिति चेत् तत्र उच्यते, इदं यत् परमेष्ठिनं मनो वा ब्रह्म संशितं येनैव ससृजे घोरं तेनैव शान्तिरस्तु नः। येन मनसा अयं रोगः समुत्पन्नः तेनैव मनसा तस्य रोगस्य शान्तिः भवेदिति। अतः अस्माकं यादृशी भावना भवति तादृशी एव सिद्धिः जायते। अतः सङ्कल्पद्वारा उत्तमोत्तमभावनां कृत्वा रोगनिवारणं कर्तुं शक्यते इति तत्र उच्यते। मनसः दुर्बलत्वे वस्तुतः रोगाणाम् आगमनं भवति। अतः तस्य मनसः बलं सम्पाद्य रोगाणां निवारणं कर्तव्यं भवति। तदर्थं च विशेषरूपेण औषधीनाम् उपयोगं कृत्वा मनोबलविकासः अशक्यः भवेत्। अतः रुग्णस्य आन्तरिकं मनोबलं सम्पादयितुं मनसः सामर्थ्यस्य धारणा भवेत्। तच्च सङ्कल्पचिकित्सया साधितं भवति। मन एव सर्वं मनो वै सम्राट् परब्रह्म मनोब्रह्म इत्यादयः मन्त्राः सङ्कल्पचिकित्सामेव प्रतिपादयन्ति। आधुनिकमनोविज्ञानशास्त्रे मनोरुग्णस्य मनोबलवृद्ध्यर्थं विशेषचिकित्सा वर्तते। तस्य एटोसजेशन् इति नाम वर्तते। यद्यपि तत्र मन्त्राणाम् उपयोगः न भवति तथापि रुग्णस्य रोगविरोधी आत्मबलं यथा वर्धेत तदर्थं प्रयासः क्रियते। आधुनिकमानसोपचारशास्त्रानुसारं यदि पश्यामः तर्हि रुबेन्स्टियन् सेज that autosuggestion means you are literally talking to yourself। तर्हि आत्मना सह स्वात्मना सह सम्भाषणमेव भवति। अस्याः उपचारपद्धतेः स्वरूपं वदन्तः कथयन्ति यत् autosuggestion is a psychological technique developed by French pharmacists at the beginning of the 20th century। It is a form of self-induced suggestion in which individuals guide their own thoughts, feelings or behavior। अत्र रुग्णः स्वयमेव स्वात्मानम् उपदिश्य मनसः सम्पादयति, येन च विशिष्टां शक्तिं सम्पाद्य सः रोगनिवृत्तो भवति। एवं रूपेण सङ्कल्पचिकित्सा काचित् वर्तते। द्वितीयचिकित्सा तु भवति सन्देशचिकित्सा, या च मनोविज्ञानशास्त्रे सजेशन् क्रियते। सङ्कल्पचिकित्सायां तावत् रोगी स्वयमेव स्वात्मानम् उपदिश्य रोगात् निवृत्तुम् इच्छति। तत्र समुपदेशकः न भवति, किन्तु सन्देशचिकित्सायां तावत् अपरः कश्चित् समुपदेशको भूत्वा समुपदेशं करोति। अत्र समुपदेशकः ज्ञानी अनुभवसम्पन्नः तथा तपश्शक्त्या युक्तः भवेत्। तस्य सदाचारसम्पन्नजीवनेन सत्यधर्मपालनेन अनुभवसम्पन्नज्ञानेन च रुग्णः प्रभावितः सन् स्वात्मानम् उद्धरति। एतद्विषये एका अत्यन्तं समीचीना कथा सर्वैरपि श्रुतपूर्वा स्यादेव। महात्मा गान्धिनः विषये एवं श्रूयते यत् कश्चित् मनुष्यः स्वपुत्रं तत्र आनीय महात्मा गान्धिनां पुरतः उपस्थाप्य
मम पुत्रः अत्यन्तं शर्करां खादति किञ्चित् उपदिशन्तु इति वदन्ति तदा 10 दिनानन्तरम् उपदेशं करोमि इति महात्मा गान्धीवर्याः उक्तवन्तः। 10 दिनानन्तरं महात्मा गान्धीवर्याः तं बालकं प्रति उक्तवन्तः अधिकशर्करसेवनं न कर्तव्यं त्यजतु इति। स च बालकः वस्तुतः तद्दिनादारभ्य शर्करां त्यक्तवान्। तर्हि पितुः काचित् संशीतिः आसीत्, अयमेव उपदेशः 10 दिनेभ्यः प्राक् कुतो न दत्तः। तदा तैः एवम् उक्तमासीत्, 10 दिनेभ्यः प्राक् तु अहं स्वयमेव शर्करासेवनम् अधिकतया करोमि स्म, इदानीं 10 दिनानि तत्सर्वं त्यक्त्वा सम्प्रति दातुं मम अधिकारः वर्तते। एतस्याः कथायाः एतदेव प्रयोजनमस्ति यत् समुपदेशकः यद् वदति तर्हि सोऽपि वस्तुतः ज्ञानी अनुभवसम्पन्नः तपश्शक्त्या युक्तः भवेत्, तदा एव तस्य वचनेन स च रुग्णः प्रभावितः भवति। एवमेव एषा एव संकल्पना आधुनिकमानसोपचारविज्ञाने सजेशन इति नाम्ना विख्याता वर्तते। आधुनिकमानसोपचारशास्त्रानुसारं suggestion is the act of process of impressing something as an idea, attitude or desired action upon the mind of another. This is the process by which a physical or mental state is influenced by a thought or idea. The power of suggestion can be used in psychology to help bring about a modification in poor behavior to positive behavior. The therapist will work with the client to use salience and vividness. अत्रापि रुग्णस्य रोगोपशमनार्थं समुपदेशकस्य उपदेशः महत्वपूर्णमस्ति। एवं रूपेण संदेशचिकित्सा आधुनिकमानसोपचारशास्त्रे एवं रीत्या अभिधीयते। तृतीयं भवति आश्वासनचिकित्सा। अस्य आधुनिकवैद्यकीयशास्त्रे मानसोपचारशास्त्रे रीअश्योरेंस थेरपी इति नाम वर्तते। अत्र समुपदेशकः रोगभयेन भीतं दुर्बलतां च गतं व्याधिग्रस्तं पुरुषं आश्वासनवचनैः समीकरोति। आश्वासनवचनैः आश्वस्तः पुरुषः रोगभयात् बहिरागत्य उत्कृष्टतां सम्पादयति। तत्र समुपदेशकः स्वानुभवपूर्णवचोभिः रुग्णस्य मनसि रोगप्रतिकारसामर्थ्यम् उत्पादयति। महता रोगभयेन सन्तप्तस्य मनुष्यस्य आश्वासनवचनेन धैर्यमागच्छति, तेन च धैर्येण सः रोगादपि बहिरागच्छति इति उच्यते। अथर्ववेदे एतद्विषये चर्चा क्रियते। मा बिभेर्न मरिष्यसि जरदष्टिं कृणोमि त्वां निरवोचमहं यष्मम् अंगेभ्यो अंगज्वर तव। नाम हे रोगी भयं त्यज न मरणं प्राप्नोसि त्वम् अहं त्वां वार्धक्यावस्थां यावत् नयामि। नाम दीर्घायुष्यं यथा भवेत् तथा अहम् उपचारं करोमि। तर्हि भवति विद्यमानान् यक्ष्णादि रोगान् अस्थिगतज्वरादिकान् च नाशयामि इत्येवं रूपेण रुग्णस्य आश्वासनं दीयते। अथर्ववेदे एकत्र सो अरिष्ट न मरिष्यसि मा बिभेर्न मरिष्यसि जरदष्टिं कृणोमि त्वाम् इति उच्यते। समुपदेशकः रुग्णम् आश्वासयति यत् हे रुग्ण भीतिर्मास्तु न मरणं प्राप्नोति भवान् अहं जीवनं प्रदाय शतायुषी करोमि इति। तथैव अन्यत्रापि प्रत्यक्सेवस्व भेषजम् इति आश्वासन संकल्पना तत्र श्रूयते। तत्र समुपदेशकः औषधीनां खादनेन अहं दीर्घायुं ददामि मास्तु मृत्युचिंता रोगचिंता वा इति। एतेन आश्वासनेन रुग्णस्य मनसि आत्मबलं विश्वासः धारणा च भवति यत् अवश्यमेव अहम् अस्मात् रोगात् मुक्तो भवामि। मानसोपचारशास्त्रे एतस्यैव रीअश्योरेंस इति नाम भवति। तत्र च रीअश्योरेंस इज अ नेचुरल साइकोलॉजिकल एंटीडोट फॉर द नेगेटिव इमोशंस ऑफ फियर, वरी, डाउट एंड अनसर्टेनिटी. Though through reassurance, a person reestablishes confidence by being made sure or certain of facts which operate to remove fear and feelings of insecurity. Atrapi bhayadi nishiddha bhavanam nishkasanartham samupodeshakah sakaratmaka chintanena tasya atmavishwasa staram unnayati yena rugnaha swasmin vidyamanam samarthyam vidyaya roga nivaranaya prayatate. Punascha sthanantaranam utarana. अथर्ववेदे इयं काचित् चिकित्सा पद्धतिः वर्तते। अस्यैव मानसोपचारशास्त्रे ट्रान्सफरेंस थेरपी इति नाम। उतरण इत्यस्य निष्कासनम् इति अर्थः। रोगस्य रोगलक्षणानां च अन्यत्र शरीरात् बहिप्रेषणम् अत्र साध्यते। एषा चिकित्सा आधुनिकमानसोपचारेषु अपि दृश्यते। अथर्ववेदे इयं चिकित्सा द्विविधा भवति। शारीरिकव्याधीनां तथा लक्षणानाम् अन्यत्र पशुवृक्षादिषु स्थानान्तरं तथा मानसिकव्याधीनां
तल्लक्षणानाम् अन्यत्र जीवजन्तुषु प्रेषणं वैज्ञानिकैः इदम् अनुमतं वर्तते यत् मनुष्यस्य अनभिष्टं निरर्थकं च भवति तदु अन्यस्य कदाचित् उपकारकं भवति अन्यस्य च निरर्थकम् अनभिष्टं च मनुष्याणाम् उपकारकं भवति अयं च कश्चन विशिष्ट दानग्रहण संबंधः तस्य उदाहरणम् एवं दातुं शक्यते यथा मनुष्याः श्वास प्रश्वास प्रक्रियया अपेक्षितम् ऑक्सीजन स्वीकुर्वन्ति एवं अनपेक्षितस्य कार्बनवायोः निष्कासनं कुर्वन्ति वृक्षास्तावत् कार्बनवायोः स्वीकारं कृत्वा ऑक्सीजन निष्कासनं कुर्वन्ति अत्र मनुष्याणाम् अनपेक्षितं यत् कार्बन वर्तते तद् वृक्षाणाम् अपेक्षितं भवति वृक्षाणाम् अनपेक्षितं यद् ऑक्सीजन भवति तद् मनुष्याणां जीवनाय अपेक्षितं भवति अतः एकस्य अनपेक्षितं निरर्थकं च अन्यस्य अपेक्षा भवति इति लोके दृष्टं क्षयरोगस्यापि एवमेव उच्यते क्षयरोगस्य जरं विषाणु भवति तद् मानवाय अपायकारकं भवति किन्तु तदेव वृक्षसंवर्धने अथवा अजावानरादीनां च कृते सहयोगी भवति उपकारकं भवति पीतरोगः मनुष्यस्य हानिकारकः भवति किन्तु हल्दी इति वृक्षस्य सैव लाभदायकः भवति एवमेव एतत् अवलंब्य शारीरिकरोगाणां यथा तथा मानसिकविकाराणामपि जडजंगमेषु स्थानान्तरं क्रियते इयं प्रक्रिया आधुनिककाले नैकदेशेषु प्रचलति तत्र उच्यते ट्रान्स्फरेन्स् थेरपी विषये तत्र आधुनिकैः ट्रान्स्फरेन्स् इन जनरल is the process of moving something or someone from one place position etc to another वस्तुतः साइकोलॉजी बेस्ड डेफिनेशन यद् वर्तते तत् किञ्चित् तत्र वैलक्षण्यम् अस्ति ते तु वदन्ति ट्रान्स्फरेन्स इज डिफाइन्ड एज ए प्रोजेक्शन ऑफ वन्स अनकॉन्शियस फीलिंग onto their therapist. The American Psychological Association explains that these feelings are ones that were originally directed towards important figures in the person's childhood such as their parents. एतद् विषये वस्तुतः मम कश्चन अनुभवः ट्रान्स्फरेन्स् थेरपी इति उच्यते तत्र मम कश्चन अनुभवः वर्तते मया श्रुतपूर्वः अनुभवः वर्तते अस्माकं विभागाध्यक्षाणां एकः अनुभवः वर्तते ते तु बनारस् मध्ये निवसन्ति स्म कॉलेज मध्ये यदा पठन्तः आसन् तेषाम् एकः सहयोगी मित्रमासीत् स च इंग्लैंड देशात् आगतः आसीत् तैः सह तत्र अध्ययनं करोति स्म कदाचित् महोदयस्य महती शिरोवेदना आसीत् बहुकालात् सा शिरोवेदना आसीत् बहूनि दिनानि ते त्रस्ताः आसन् तर्हि एकदिनं तेषां मित्रं सः पृष्टवान् किं जातमिति महती शिरोवेदना मम बहुभ्यः तत्र वर्षेभ्यः वर्तते तदा सः किं कृतवान् अस्तु एतद् रूप्यकद्वयं कोशात् निष्कास्य दत्तवान् वस्तुतः तर्हि किमर्थम् एतत् चेत् इदानीम् एतद् रूप्यकदानेन भवतां शिरोवेदना मया गृहीता इति सः उक्तवान् वस्तुतः श्रोतुम् एतत् तु अन्यथा भाति किन्तु इंग्लैंड देशस्य सः कश्चन उत्तमः छात्रः आसीत् तत्र रिसर्च कर्तुम् आगतः आसीत् तदा तैः उक्तम् अनन्तरम् अहं पृष्टवान् तर्हि शिरोवेदना न्यूना जाता वा ते वस्तुतः उक्तवन्तः मम ततः परं शिरोवेदना नासीत् इति तर्हि आश्चर्यं नाम एतादृशी काचित् चिकित्सा पद्धति लौकिकी तत्र वर्तते इंग्लैंड देशेपि वर्तते इदानीं तस्य वैज्ञानिकं कियदस्ति इति न ज्ञायते किन्तु कश्चन अनुभवस्तु अत्र प्रमाणरूपेण वर्तते येन अस्माभिः ज्ञातुं शक्यते तर्हि अहं भवतः रोगं स्वीकरोमि तर्हि तस्य रोगस्य स्थानान्तरणं भवति कदाचित् सः रोगः एकस्य कृते हानिकारकः भवेत् अपरस्य कृते हानिकारकः न स्यात् तर्हि एवं दानप्रदान सम्बन्धः सः वर्तते इदानीं वस्तुतः एतत् वैज्ञानिकं वा न इति न ज्ञायते किन्तु लोके तादृशः तत्र उपचारविशेषाः वर्तन्ते येषां वैज्ञानिकस्तरः एतावता न निश्चितः किन्तु तस्य फलम् अनुभूयते अतः अस्माकम् अथर्ववेदेषु अपि एवं अथवा ज्योतिषशास्त्रेपि कश्चन ग्रहः वर्तते तस्य प्रभावः वर्तते तर्हि कदाचित् वृक्षस्य उपरि अथवा अन्यस्य जडजङ्गमानाम् उपरि तस्य प्रभावं स्थापयन्ति यथा अस्माभिः श्रुतपूर्वघटना नाम इदानीं मङ्गलदोषेण कश्चित् ग्रस्तः अथवा ग्रसिता वर्तते चेत् पूर्वं विवाहः वृक्षेण सह इत्यादिकं कुर्वन्ति तद् अस्माभिः श्रुतं तस्य कियत् शास्त्रीयमस्ति महत्त्वम् अथवा मौल्यं तदहं न जानामि किन्तु एतत्तु श्रुतपूर्वविषयाः अतः एवं प्रपञ्चे विद्यमानाः ये अन्ये विषयाः सन्ति तैः सह आदानप्रदान सम्बन्धद्वारा तादृशम् अपि उपचारपद्धति तादृशी काचित् तत्र वर्तते अतः
अयं विषयः तत्र मया श्रुतः आसीत्, अतः अत्र ट्रान्स्फरेन्स् थेरपि मध्ये तर्हि विदेशेषु अपि एतादृशी व्यवस्था वर्तते इति अस्माभिः ज्ञातुं शक्यते। तर्हि एवं रूपेण यदि वयं पश्यामः अस्माकं भारतीयपरम्परायां तादृशाः बहवः विषयाः सन्ति, येषां विषयाणां वस्तुतः वैज्ञानिक आधारोऽपि अस्ति, किन्तु अस्माकम् आचार्याणां यथा कथनमस्ति केवलम् अस्माकं समीपे अस्ति इति उक्त्वा प्रयोजनं नास्ति। सम्प्रति साम्प्रतिकं यत् चिन्तनं वर्तते तेन सह समन्वयं कृत्वा यदि एतस्य शास्त्रस्य अथवा अस्माकं ज्ञानस्य प्रसारः भवति चेत् तद् वस्तुतः लोके इतोपि उत्तमम् अथवा प्रचारं गच्छेत्। अतः वस्तुतः विषयाः अधिकाः सन्ति, किन्तु आचार्याः अत्र आगताः सन्ति, अतः अधिकं कालं न स्वीकरोमि। केवलं सम्प्रति भारतीयज्ञानपरम्परायाः विषयः वर्तते, अतः तेन विचारेण अस्माभिः किञ्चित् चिन्तनं कर्तव्यमस्ति। अस्तु, बहु सुवर्णतया उक्तं भवद्भिः। तत्र मनोवैज्ञानिकचिकित्सा निमित्तं भेदे या व्यवस्था वर्तते तस्य इदानीं प्रयोगः कुत्र भवति, कस्मिन् कस्मिन् आतुरालये तद् भवति वा, कुत्र कस्मिंश्चित् आतुरालये। न वस्तुतः अस्माकं वेदोक्त अहं किं दर्शयामि, सम्प्रति सैकोलॉजी माध्यमेन इदानीं मानसोपचाराः भवन्ति, तत्र याः चिकित्साः उक्ताः सन्ति तेषां तत् साम्यम् अस्माकं वेदेषु अपि वर्तते। इदानीं वस्तुतः कश्चित् वेदज्ञः वर्तते, वेदपण्डितः वर्तते, सः कर्तुम् अर्हति न इति न, किन्तु तस्य कश्चन तत्र वैद्यालयम् इत्यादिकं भवेत् तथा तु वक्तुं न शक्यते। एतद् विषये वस्तुतः डॉक्टर् अत्र यत् तन्मे मनः शिवसङ्कल्पमस्तु, शिवसङ्कल्प सूक्तम् अस्ति न, तत्र शिवसङ्कल्प सूक्त अनुसारम् ऑटो सजेशन इति उच्यते न मनस्तात्विकी चिकित्सा। सत्यं सत्यं। तस्यापि प्रयोगः तत्र कुत्रचित् कर्तुमपि शक्यते। तत्तु वस्तुतः वयं जीवने ऑटो सजेशन रूपेण भवामः। कदापि इदानीम् एकं दुष्कृतं मया कृतं तर्हि आत्मानम् अहं स्वयमेव उपदिशामि, अरे एतत् मया अयं दोषः आचरितः, परन्तु एतादृशं तदपि ऑटो सजेशन विधिवत्तया इदानीं मया सर्वण्य देशे दृष्टं, तत्र ते यस्य मानसिक संताप वर्तते तस्य चिकित्सां कुर्वन्ति संगीत नाना प्रकारकाणां रागाणां सहायेन। स्वपिति खट्वायाः उपरि अधः तत्र यन्त्राणि सन्ति, यन्त्रस्य वादनं करोति, क्लासिकल म्यूजिक भारतीय सत्यं संगीत माध्यमेन करोति, राग संगीतेन। तथैव तन्मे मनः शिवसङ्कल्पमस्तु इति सस्वर पाठेन कस्यचित् चिकित्सा अपि यदि विहिता स्यात् तर्हि तस्य फलं भवति न वा इति द्रष्टव्यम्। न तत्तु अहं चिन्तयामि तन्मे मनः केवलम् अस्य जपेन न भवति, तत्र विद्यमानं यत् ज्ञानमस्ति तत् आत्मसात् अस्माकं यथा भवेत् तथा भवेत्। केवलम् उक्त्वा प्रयोजनं नास्ति, तादृशी स्थितिः अस्माभिः सम्पादनीया। अतः तत्तु ऑटो सजेशन इति स्वकीयं भवति, तदर्थं समुपदेशकः न भवति खलु। स्यात्। ओके। मनस्तात्विका अपि तस्य प्रयोगं कृत्वा ये वेदपण्डिताः सन्ति, सत्यं सत्यं कुर्वन्ति, तेपि कर्तुं शक्नुवन्ति। सत्यं सत्यं। धन्यवादः।